देवता संभवान् अपामं सोमम् अमृतम् अमुम् इति सोम प्रशंसा वाक्यम् अक्षमय वै चातुर्यस्य वाजिन सकृतमिति तु सकृत्व संशयम् तस्मात् ब्रह्म सिद्धान्ता एत इति न एतद् वाक्यमनुरोधेन पूर्वोक्त सिद्धान्तेन दूषणम् आशङ्कनीयमिति भावः ननु भक्ति मार्गो अपि तद् उक्त न्यायेन न संगच्छते विष्णु ही सेवा शिवो ब्रह्मा वायते गुणाभिमानिन प्रतिनियत कार्य कर्तार स्वाध्यानमेव स्वभक्ताय कार्यं कुर्वन्ति अतः त्रिगुणमयं पुरुष नारायणो ब्रह्माण्डाभिमानी गुणैः कृत्वा सत्वरजतमोभिः भिन्न सदुपाधिभेदेन जीवभेदेन वा इत्यादि करोति इति अल्पधातुत्वात् किं भक्ति मार्गेणपि गुणमयत्वात् सोऽपि तिरोहितानन्देति राजसेवकत्वात् अन्योन्य उपधावनम् अपेक्षते दासचेत तथा पुराणे लोके च इति यस्मार्तानां मतं तदपि निराकर्तव्यम् अनता पूर्वोक्त मार्गो न सिद्ध्ये इति त्रिगुणमया अपमानिति यो भजिन्या वेद सोऽपि यद्बोधकृत भगवतः स्वरूपज्ञानादेव जायते स्म पसिदा अर्थ स्मार्थ शब्दवाच्यम् ते अयमाचक्षते सा च एका भगवद्विभूतिः न तो तावन्मात्रो भगवान् भक्ति मार्ग प्रतिपाद्य किन्तु पुरुषोत्तमेति बहुधा निरूपितम् ननु पुरुषोत्तमत्वं पक्षे अपि यद् अज्ञानं स्यात् मूलभूतस्य तदान् स दोष तदवस्थः अतएव केचित् मूलभूतमेव ब्रह्मम् अज्ञान आश्रयो विषयः चाहुः आश्रयत्व विषयत्वं भागिनी निर्विभागः चितिरेव केवलम् पूर्वसिद्धा तमसो हि पश्चिमो नाश्रयो भवति नापि गोचरति अयमपि पक्षो निराकर्तव्यम् अन्यथा भक्ति मार्ग परमार्थ परमार्थायि न स्यात् अतो निषेधति त्वयि न तथा परत्र स भवेद् अवबोधरसेति त्वयि पुरुषोत्तमे स अबोध कथमपि न प्रवर्तते तद हेतुद्वयम् तद परत्रेति अवबोधरसेति च आदिवर्ण तमस परत्वात् यः सर्वत्र सर्वशक्ति इति सत्यं ज्ञानम् अनन्तं ब्रह्म इति स्वप्रकाश चेदात्मा इत्यादि श्रुति सहस्रै अज्ञान संबंधो निराक्रियते ज्ञानस्यापि यो रस परमाणु भवरूप स एव आत्मस्वरूपमासीत् अतो मतान्तराणां भ्रान्तिमूलत्वात् निर्दुष्टत्वात् च भगवान् मार्गस्य भगवान् सेवेति सिद्धम् भ्रान्तिमूलतया सर्व समयानां युक्तिता न तद्विरोधात् कस्माख्यं परं ब्रह्म तजेद्वद श्रुतिभार सम्पूर्णम् एवं सिद्धान्तान्त्राणि परिहृत्य भक्ति मार्ग स्थापिते अपि जगत्कर्तृत्वं स्व आश्रयत्वादि धर्माणां महात्मार्थम् अङ्गीकरणेन तद्गतो दोष प्रसज्येत तदा परः सहस्र दूषणानां सम्भवेऽपि दोषाद्वयं मुख्यं जगत् आश्रयत्वेन जगत् सम्बन्धि दोष समूह उपादानत्वाच्च भगवत्येव भवति जीवस्य भगवते काम क्रोधादि सर्वदोषा भगवते भवन्ति एतद् उभय परिहारार्थं सदैव मनयति आदौ जीव भावे यानि दूषणानि तानि परिहन्ते मन एव ते दोषा न तु जीवस्य तथा सदैव विषमतो निरूपयितुं न शक्यते न सदासीनो सदासित इति च मना तादृशं रूपं सदसदात्मकमिति तथापि तस्य सत्त्वं सहजं सत्त्वं तु आगन्तुकमिति श्रुत्यादीनां ज्ञायते इति सदैवेति उपमया निरूपितं तस्य उभयात्मकत्वे हेतुमा त्रिबोधेते गुणतयं वेष्टितं ततः सत्त्वांशे सत्त्वं सम्भवति अंशद्वयं तु सत्त्वमिति एतादृशस्य प्रकाशं न जीवसम्बन्धात् किन्तु तदेव विभाति मनसोवस्य सर्व इदं बभुव न अन्यस्य मनोवशम् अनुयाय भीष्मो हि देव सहज सह्यानिति श्रुति मनसो महात्मा न एतद् महात्मं जीव आश्रयत्वेऽपि घटते ननु वस्तु भगवदाश्रयत्वेनैव तस्य महात्मं तथापि तद्दोष सम्बन्ध स्यादेवेति चेत् तत्र आमनो जायते
मनोस्पर्यन्तमे परिभ्रमणे तस् मनस स्वभाव पूर्णस्तब्दारभ्य महत्तत्त्वपर्यन्तं जीवगण तत् मनुष्यो मध्यस्थ मनस्य सर्वेषामर्थे भगवान् नियुक्त सर्वत्र परिभ्रमन्ति यथा तस्य परिभ्रमणं सम्भवति तदा अंशभेद सामर्थ्यं वा कल्पनीयम् उत्पत्तोतास्येक प्रतिपादनात् अतः मनुष्यपर्यन्तमेव यावत् परिभ्रमन्ति तावत् असत् सदैव प्रतिभाति अग्रे तु सदैव कच्चित् असदैव प्रतिभाति तस्मात् कामादिदोषाणां मनोमूलत्वात् मनसा च तस्य स्वाभाविकं न भवतीति न दोषेण भगवति दोषः नित्यं परिहरति सदपि ब्रूषन्तीति अभिमर्शो ज्ञानम् आत्मविदो अत्यन्तं प्रमाणभूतः इदं शेष जगत् सर्वं नाना प्रकारेण भ्रान्तदृष्ट्या भासमानमपि आत्मत्वेव सर्वदेव अभिमृश्यन्ति सर्वब्रह्मत्वेन जानन्ति मनस्वापि अत्र दोषपरिवृतम् इंद्रजाले कश्च अन्यत्र प्रदर्शन सामर्थ्यं गुणं न तु दोषो भवति तथा मनसोऽपि कामादिवासनं गुण एव कौतुकार्थत्वात् वस्तुतः ब्रह्मेव आत्मवेदिते च वचनात् तेषां ज्ञानम् आत्मनि प्रवचितम् अतः आत्मा परमार्थ सत्य स एव यदि सर्वं कथम् असत्यताम् आशंक्य इत्यर्थ यथापि युक्ति वक्तव्येति चेत् तथा न हि विकृति त्यजन्ति कनकस्य तदा आत्मदयेति कनकस्य विकृति कुण्डलादिकं कनकार्थिनो वणिज किं त्यजन्ति अपि तु संग्रह्यन्तेव तथापि धियात् तदा आत्मदयेति कनकात्मतया ननु कनकोपादानमिति मध्ये दैवान्तरापूर्ते विक्रते कनकतया ग्रहणं युक्तम् जगत् जडोत्पादकत्वं जीवसामग्र्यपूरितं कथं भगवान् इति चेत् तथा स्वकृतमनुप्रविष्टम् इदमिति स्वनेव कृतम् आत्मोपादाकं स च आत्मानं स्वयं कुरुत इति श्रुतेः स्वनेव च अनुप्रविष्टं तत्सृष्टा तदेव अनुप्रविशयति अतो जगत तत्स्थिता च सामग्री भगवान् इति इदं सर्वम् आत्मत्वेवावस्थितं तदा सर्वस्यापि ब्रह्मत्वं कस्य दोषः कुत्र भवेत् मतान्तरयो दोषाणां दोषत्वं ब्रह्मवादे तु ब्रह्मत्वमेव सर्वम् अविरुद्धम् जीवानां ब्रह्मरूपत्वात् दोषापि च मानसां जगश्च सकलं ब्रह्म ततो दोषः कथं भवेत् श्रुतितेर् सम्पूर्णम् एवं भगवती दोषान् परिहृत्य भक्तिमार्ग भगवान् निर्दिष्टो निरूपित इदानीं फलतो दोषं परिहरन् भक्तानां दोषं निराकरन्ति तव परिचरन्ति इति ये त्वां परिचरन्ति उत त एव निवृत्ति मृत्यो शिरपदात् आक्रमन्ति तथापि न ज्ञानात् किन्तु ज्ञात्यो अभिगम्यम् अनेन भगवतो दानं तिष्ठतो सेवामात्रेणैव मृत्योजयो भवति इति उक्तम् सर्वस्यापि द्वयम् अभीष्टम् दुःखानि सुखावाप्ति चेति ततः सुखम् भगवतेव सिद्ध्यति न अन्यतेति निरूपितम् दुःखानिरपि भगवत्सेवया न अन्यतेति निरूप्यते दुःखानाम् अवधि मृत्युः स कर्मानुसारेण प्राणिनो दुःखं प्रयच्छति सर्वकर्मापेक्षा भी दुःख धातुरवग्नं महान् च अतिक्रम्य शिरोमर्दनरूप बहवेव दुःखं प्रयच्छन्ति तदपि तेषां भगवद्भजन साधनं ततः कुतः सेवां दुःखं ततः कुतः तेषां दुःखं स्पष्टमेव मृत्युमूर्ते पददानं ध्रुवे निर्मितं ये निरन्तरं सेवां कुर्वन्ति ते सेवार्थं वैकुण्ठे अपि अपेक्षन्ते इति देहान्तरादि निर्माणे कदाचित् संस्कारनाशो विलम्बस्य भवेदिति तदेव शरीरं गृहीत्वा ते सेवार्थं दूतं गच्छन्ति तदा मध्ये प्रतिबन्धकत्वेन मृत्युचिदायति तदा तं दृष्ट्वा अभीता एव तस्य अवज्ञां कृत्वा आरोहे निश्चय कामेव तत्शिरस्यम् आक्रमणं कुर्वन्ति मृत्यो शिरो महासासने तेषां करणं पदा शिरो अधिरोहणम् आदिभौतिक व्यवस्था ऐसा आध्यात्मिकं तु देहि दैहिक वैदिकादि धर्म